गजाननपद्मार्गं गजाननमघर्निशम् अनेकदन्तं भक्तानां एकदन्तम् उपास्महे श्रीमहागणपतये नमः कुरभे सर्वलोकानां विसजे पवलोकिनां निदये सर्वविद्यानां दक्षिणामूर्तये नमः अस्मत्कुरुचरनारविन्दाभ्यां नमः पीताम्बरं गरविराचित शंक चक्रम् कौमोत गिसरसिज्चं करुना समुत्रम् राता सहायं अधिसुंतर मन्दखासं वातालेगेसं अनिशं खृदिभावयामी। दशखम गेलू व्रह्मा देवरें तवम् वैकुंट दर्शनम् एवंच एवंदेवत्त दूर्धश दशात्मगजगरूपेण जातः पुनः तस्यो त्वं चलु सत्यलोकनिलये जातो जिता स्वयं यं शंसन्ति हिरण्यगर्भमखिल त्रैलोक्यजीवात्मकं यो बोत् नाना शुश्रूक्ष सोऽयं विश्वविसर्गदत्तहृतयः शम्भष्यमान स्वयं बोधं कल्पनवाप्य विश्वविषयं चिन्ताकुलस्तस्ति तावत्त्वं जगतां पते तपतपे एवं कि वैहायसीं वाणीं येन मशि श्रवश्रुतिसुकां कुर्वं तपः प्रेरणां सुकोऽसौ मामवदुमानिति जला पूने जगन्मण्डले दीक्षुद्वीक्ष्य किमप्यनीक्षितवता वाक्यात्मुत्पश्यता दिव्यं शश्रमात तपसा तेन त्वमारातितः तस्मै दशितवानसि स्वनिलयम् वैकुण्ठमेकाद्भुतम् माया यत्र कथापि नो विकुरुते पाते जगद्व्यो बगिः शोकक्रोधविमोहसत्त्वसमुखा भावास्तु दूरं गताः सान्त्रानन्दजरीच यत्र परमज्योतिप्रकाशात्मके तत्ते तामविपापितं विजयते वैकुण्ठरूपं विपो यम चतुर्भुजरिमणिश्यामता दिशो नाभूषणरत्नी तिशो राज भक्ति प्राप्त तथा विदोन्नत पता दिव्यन्दी दिव्या ज तामनिरस्त तत्तेतामनिरस्तसर्वशमलं वैकुण्ठरूपं जयेत् नानादिव्यवधूजनैरभिभृता विद्युल्लता तुल्यया विश्वोन्मातनकृत्य गात्रलतयां विद्योद्धि दशान्तराम् त्तांबुजर कुतुका लक्ष्मी स्वयं लक्ष्यते यमयनीय दिव्य विपवाम तत् पदम देहि मे तत्रैवं प्रदिदर्शिते निजपते रत्नाशनात्यासितं पार्श्वत्कोटिलसत्किरीडकटकात् आकल्पदीप्ताकृती श्रीवस्साङ्कितात् कौतुभमनि श्यायारुणं कारणं विश्वेषां तव रूपमैक्षतविधिः तत्ते विपो पातु मे कालाम् पोतकलाय कोमलरुचि चक्रेण चक्रं दिशाम् आवृण्वानम् उदारमन्दहसित छ्यन्दप्रसन्नाननं राजःकम्बुकताशिपङ्कजतर श्रीमद्भुजामण्डलं स्रष्टुस्तुष्टिकरम्ब पुस्तव विपो मत्रोगमुद्वासयेत् दृष्ट्वा संवृतसम्भ्रमकमलभुः त्वत्पादपादोरुहे हर्षवेशवशं वतो निपतिताः प्रीत्याघृ कृताति भवान् जानस्यैव मनीषितं मम विपो ज्ञानं तथा पातय द्वैदाद्वैद भव स्वरूप परमित्या षष्टतं त्वां भजे आताम्रे चरणे विनं हस्तेन हस्ते स्पृशन् बोधस्ते भविता बो न शर्गविधिभिः बन्धोभि सञ्चायते इत्याभाषकिरं प्रदोष्य नितराम् दचिकूट स्वयं सृष्टौ तम समुतर्य स भगवन उल्लासोल्लाक श्रीहरे नम श्रीहरे नम श्रीहरे नम ओम श्री हरे नम ओं श्री, श्री नारायणी ऐसक एवं देव चुर्दशात्मक जगत रूपेण जात सस्योत्वम कलु सत्य लोक निलये जातो सिदातः स्वयं यम संसंति हिरण्यगर्भ मखिले त्रैलोक्य जीवात्मकम् यो भूस्पितर जो विकार विकासं नाना श्रशिक्षा रसः सोयं विश्व विसर्ग दत्त हृदयः श्यम स्वयं खलुन व्य विश्विषय चिंताकुलस्तिवाम जगदा पदेत बतहम भी वह हासी वाणी एन अशिश्रव अशिश्रव श्रुति सुखा कुप प्रेरणा सो सौमा माम वद मम वद पूर्णे जगण मंडले दिक्षु द्विक्ष किमप्य निश्चितवथा वाक्यर्तम उत्पश्यता दिव्यम वर्ष सहस्रम सह, सहस्रम अदत अदप्त तपसा ेनत्वम् आरातित तस्मै दर्शितवानसि स्वनिलयम् वैकुण्ठमेकात्पुदम् माया यत्र कदापि नो विग्रुतु विगुरुते बाधे जगद्व्यो बैः शोकक्रोधविमोगसात्त्वसमुखाः भावस्तु दूरं सान्त्रानन्दझरी च यत्र परम ज्योतिप्रकात् प्रकाशात्मके तथेदाम विबाविदम् विजयथे वैकुण्ठरूपम् विभो यस्मिन्नाम चतुर्पुजा हरिमणि श्यामावदादत् नानाभूषणरत्नदीपितदिशो राज विमानालयाः भक्तिप्राप्त तदा विदो न की व्यन्ति दिव्या जनाः दत्ते दामनिरस्त सर्वशमलम् वैकुण्ठ रूपम् नाना नानादिव्यवधुर्जनैः अभिवृथा व्युत्युल्लथा तुल्यया विस्मोन्मादनहृद्य गात्रलथया विद्योतिदाशान्दरा त्वत्पादाम्बुजसौरभैगुरुघात् लक्ष्मीक् स्वयं लक्ष्यते यस्मिन् विस्मयनीय दिव्यविभवाम् दत्ते पदं देहि मे दत्रैवं प्रदि निजपते रत्नास आद्यासितं बास्वत्कोडिलसत्किरीड घटात् आकल्प दीपाकृती श्रीवत्साङ्गितम् आत कौस्तुभमणि छायारुणं कारणम् विश्वेषां तव रूपमैक्षत विधिः दत्ते विभे बातु विभो बातु मे लाय कोमलरुचि चक्रेण चक्रं दिशाम् आवृण्वाणमुदारमन्तमसित स्यन्द प्रसन्नाननम् राजत्कम्बुकधारि पङ्कचदर श्रीमद्भुजामण्डलम् षष्ठुस्तुष्टिकरं वभुस्तव विभो मत्रोगम उद्वासये दृष्ट्वा संप्रद संप्रमक कमलबू त्वत्पाद पादोरुहे हर्षावेश वशं बधो निपतिदह प्रीत्या कृदार्थी भवन जानास्येव मनिक्षितं मम विभो ज्ञानं तथा पादय द्वैथा त्वैद भवत्स्वरूप परमिदि आसष्टथं त्वाम् भजे आदाम्रे चनर् आदाम्रे चरणविनम्र अदथम् हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिभिः बन्धोऽपि सञ्जायते इत्याभाक्षगिरं प्रदोक्ष्य नितराम् तच्चित्तगूढ ृष्टौ तं समुदैर्य सद्भगवन् उल्लासयोल्ला उल्लासयोल्लागता नारायण अखिलगुरु भगवन् नमस्ते ॐ श्री